अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः विरोधे प्रकाशितं खड्गे इत्येतस्य विवादित वक्तव्यम् आलक्ष्य आवृतं कांग्रेस दलं भाजपा इत्येतेन दलेन निर्वाचनायोगे पञ्जीकृता तावत् प्रतिदेवना। खड्गे इत्येतत् पक्षतः विहितायाः स्पष्टतायाः अनन्तरं भाजपा इत्येतस्य दलस्य प्रत्युत्तरपरः आरोपः। पश्चिमबंगाल तमिलनाडु राज्ययोः श्वः आयोजयिष्यमाणाय विधानसभा निर्वाचनाय निर्वाचनायोगेन सम्पूरिताः सकलाः अपि सज्जताः। तावत् पश्चिमबंगाल राज्ये गिग वर्कर इत्येतेषां कर्मिणां जातमस्ति निर्वाचन प्रबन्धनार्थम् उपकल्पनम्। अपरत्र कार्यालयं गम्यमानेभ्यः द्विचक्रिका चालकेभ्यः प्रादीयत नियमगतं शैथिल्यम्। पश्चिमबंगाल राज्ये द्वितीय चरणात्मकं निर्वाचनम् आलक्ष्य सवेगः समाचर्यमाणः निर्वाचनपर प्रचारः। एकतः अमितशाहस्य जनसभा मार्गीयः प्रचारः च निश्चितौ। अपरतः ममता बनर्जी इत्येतस्याः अपि निर्वाचनप्रचारस्य अस्ति कार्यक्रमः विनिर्धारितः। जर्मनी देशस्य यात्रायां गतः रक्षामन्त्री राजनाथ सिंहः पश्चिमेशिया क्षेत्रस्थितिम् आलक्ष्य प्रकटितवान् चिन्ताम्। असौ उक्तवान् होर्मुज् स्ट्रेट् इत्यत्र सततं जायमानायाः अस्थिरतायाः भारते दृश्यते साक्षात् प्रभावः। ट्रम्प इत्येतेन कृता ईरान देशेन समं प्रवर्तमानस्य अस्थायि युद्धविरामस्य अग्रे वर्धनपरा घोषणा। ईरान देशेन अपि तावत् युद्धविरामवर्धनपरा घोषणा प्रतिपादिता। सहैव उक्तं ट्रम्प इत्येतस्य आक्रमणपरं षड्यन्त्ररूपं सर्वं। तत्रैव संयुक्तराज्यामेरिकादेशस्य होर्मुज् स्ट्रेट् इत्यत्र नियन्त्रणं तु प्रवर्तमानमेव। महिला वर्गीयायां क्रिकेट प्रतियोगितायां भारत दक्षिणाफ्रिका दलयोः मध्ये जोहान्सबर्ग इत्यत्र स्थिते क्रीडाङ्गणे तृतीया 20-20 प्रारूपान्विता स्पर्धा अद्य। पञ्चस्पर्धा समन्वितायां क्रिकेट शृङ्खलायां भारतस्य कृते अस्ति महत्त्वपूर्णं स्पर्धा दिनमद्य। साम्प्रतं वार्ताः विस्तृतीकृताः। कांग्रेस दलस्य अध्यक्षः मल्लिकार्जुन खड़गे इत्यसौ प्रधानमन्त्रिणं नरेन्द्रमोदिनम् आलक्ष्य विवादितं वक्तव्यं प्रकाश्य आवृतं गतः। तमिलनाडुराज्ये निर्वाचनप्रचारावधौ खड़गे इत्यसौ प्रधानमन्त्रिणम् आलक्ष्य आपत्तिजनकशब्दस्य प्रयोगं विहितवान्। तदनन्तरं भारतीय जनता पार्टी इत्येतेन दलेन निर्वाचनायोगः निवेदितः अस्ति यत् असौ मल्लिकार्जुन खड़गे इत्येतेन प्रकाशिते आपत्तिजनकवक्तव्यसम्बन्धे तत्कालमेव संज्ञानं स्वीकुर्यात्। अथ कांग्रेस दलस्य अध्यक्षं सार्वजनिकरूपेण क्षमायाचनार्थं च विनिर्दिशेत्। एतस्मिन् विषये प्रदत्ते ज्ञापने एतदपि उक्तमस्ति यत् निर्वाचनायोगः भारतीयन्यायसंहितायाः धारानुगुणं खड़गे इत्येतस्य विरोधे समुचितं दण्डात्मकं नियामकं च कार्याचरणमपि समारभेत। तावत् केन्द्रीय मन्त्रिपदासीनायाः निर्मला सीतारामन् इत्येतस्याः किरण रिजिजू इत्येतस्य अथ अर्जुन राम मेघवाल इत्येतस्य च नेतृत्वे भाजपा दलस्य प्रतिनिधिमण्डलम् अद्य निर्वाचनायोगं सम्मिल्य एतस्मिन् प्रकरणे विशिष्य चर्चां कुर्यात्। तमिलनाडु राज्यस्य सकलेभ्यः आसनेभ्यः अथ पश्चिमबंगाल राज्यस्य प्रथमचरणस्य मतदानं च आलक्ष्य निर्वाचनायोगेन सकलाः सज्जताः सम्पूरिताः सन्ति। राज्ययोः निर्वाचनप्रक्रिया सुचारुतया निष्पक्षरीत्या च सम्पन्ना भवेत्। एतदर्थं निर्वाचनायोगेन व्यापकाः सुरक्षाप्रबन्धाः समुपकल्पिताः सन्ति। तावत् यत्र पश्चिमबंगाल राज्ये गिग वर्कर इत्येतेषां कर्मिणां निर्वाचनप्रबन्धनार्थम् उपकल्पनं जातमस्ति। अपरत्र कार्यालयं गम्यमानेभ्यः द्विचक्रिका चालकेभ्यः तत्र नियमगतं शैथिल्यं प्रादीयत। पश्चिमबंगाल राज्ये द्वितीय चरणात्मकं निर्वाचनम् आलक्ष्य सवेगः निर्वाचनपर प्रचारः समाचर्यमाणः अस्ति। तत्र राज्ये एकतः अमितशाहस्य जनसभा मार्गीयः प्रचारः च निश्चितौ। तत्रैव ममता बनर्जी इत्येतस्याः अपि अद्य निर्वाचनप्रचारस्य कार्यक्रमः विनिर्धारितः अस्ति।
रक्षामंत्री राजनाथ सिंहः गतदिने बर्लिन नगरे जर्मनीदेशीयां संसदीय रक्षा सुरक्षा स्थायी समितिं सम्बोधितवान्। अत्रावसरे समितेः अध्यक्षः थॉमस रोवेकम्प इत्यसौ अथ अन्ये सांसदाः तदीयं स्वागतं विहितवन्तः। रक्षामंत्री भारत जर्मनी देशयोः मध्यगतायाः रणनीतिकसहभागितायाः प्रशंसां विहितवान्। तत्रैव असौ पश्चिमेशिया क्षेत्रस्थितिम् आलक्ष्य चिन्तां प्रकटितवान् अथ उक्तवान् यत् होर्मुज् स्ट्रेट् इत्यत्र जायमानायाः स्थिरतायाः वस्तुतः भारते साक्षात् प्रभावः दृश्यते इति। सहैव रक्षामंत्री राजनाथ सिंहः तत्र जर्मनी देशे हम्बोल्ट् विश्वविद्यालयस्य एशियावर्तिनि अफ्रीकीयाध्ययनसंस्थाने कार्यरतैः सदस्यैः समं संवादं साधितवान्। सममेव असौ विश्वविद्यालयपरिसरे स्थापितस्य गुरुदेव रवीन्द्रनाथ टैगोरवर्यस्य प्रतिमाम् उद्दिश्य पुष्पाञ्जलिं समर्प्य भारत जर्मनी देशयोः सांस्कृतिक-बौद्धिकसम्बन्धानां सुदृढीकरणविषयं सविशेषं वर्णितवान्। अद्यतनकाले संस्कृतभाषायाः यावान् प्रविध्यादिपरः प्रसारः सुशकः तावान् न कदापि आसीत्। तावत् संस्कृतप्रसारकर्मणि एतस्मिन् भाषायाः सरलः परं मानकः प्रयोगः अत्यावश्यकः, परन्तु संस्कृतस्य शास्त्रीयप्रयोगः अपि अस्माकं परम्परायाः मूलाधारः एव। अतः यथायुगम् आवश्यकं यद्वयं सरलतां च शास्त्रीयतां च सम्यक् संयोज्य संस्कृतं प्रसारयेम इति संस्कृतभारत्याः अखिलभारतीयाध्यक्षः प्रोफेसर् रमेशकुमार पाण्डेयः आचिरादेव निरूपितवान्। वस्तुतः संस्कृतं तु सुन्दरमेव अस्ति। संस्कृतम् उभयविधं भवति, सरलमपि कठिनमपि। ये पंडिताः भवन्ति, विद्वांसः भवन्ति, यैः शास्त्रं सम्यक् अधीतम् अस्ति, शास्त्रीयभाषायाः व्यवहारं ये जानन्ति, तेषां कृते किमपि कठिनं न भवति। किन्तु इदानीं युगः भिन्नः अस्ति, परिवर्तितः। सर्वे तावत् तथा न भवन्ति। भाषायाः तेषां प्रावीण्यं तथा नास्ति। अतएव तेषां कृते सरलं संस्कृतम् अपेक्षितं भवति। अनेन खलु सरलसंस्कृतेन सर्वेषाम् अवगमनं सहजतया भवति। ते सरलतया सहजतया संस्कृतं पठितुमपि शक्नुवन्ति। ये सामान्याः जनाः सन्ति, यदि तेषां समक्षं वयं कठिनं संस्कृतम् उपस्थापयामः तर्हि तेषां काठिन्यं भवति। ते भीताः भवन्ति अर्थात् पलायिताः भवन्ति। किन्तु तेषाम् आकर्षणं भवतु। संस्कृते यत् निबद्धम् अस्ति तस्य ज्ञानं यावत् न भवति तावत् आकर्षणमपि न भवति। तदर्थम् अयं प्रथमः मार्गः अस्ति, सरलमार्गः। तो सुललितम् अथ च मानकं यत् संस्कृतं, सरलं संस्कृतं वर्तते, तेन मार्गेण शास्त्रीयं यत् संस्कृतं वर्तते तत्र गन्तव्यम् अस्ति। तर्हि अयमेव वस्तुतः सिद्धान्तः अस्माकम् अस्ति इदानीं। तावत् संस्कृतभाषायाः सरलमानकस्वरूपार्थं व्याकरणशास्त्रस्य तदाधृतानाम् अन्येषामपि उपक्रमाणाम् उपादेयत्वम् अस्ति एव इति न्यरूपयत् काशी विद्वत्परिषदः मन्त्री प्रोफेसर् रामनारायण द्विवेदी। व्याकरणशास्त्रम् आधारीकृत्य यदा अध्ययनम् अध्यापनं भवति तदा अत्यन्तं सुष्ठु सरलतया संस्कृतमातुः रक्षायै कृतप्रयत्नाः ग्रामे ग्रामे नगरे नगरे तत्र व्याकरणशास्त्रमपि आधारीकृत्य यथा काश्यां शास्त्रार्थपरम्परायाः संरक्षणे वयं तत्पराः सन्ति। संस्कृतभारत्याः अपि तत्र कार्यं कुर्वन्ती अस्ति। यथा शलाकापरीक्षा वर्तते, प्रतिशास्त्रेषु तत्र शास्त्रम् आधारीकृत्य शलाकापरीक्षा भवति। संस्कृतभारत्याः एवमेव कार्यं कुर्वती वर्तते। संस्कृतं नाम भारतस्य प्राचीनतमा भाषा या ज्ञानविज्ञानसाहित्यस्य मूलाधारस्वरूपा। एवमेव तमिलभाषा अपि जगतः प्राचीनतमासु भाषासु एका या समृद्धया परम्परया शोभते। भाषयोः द्वयोः मध्ये एवं न केवलं प्राचीनता प्रत्युत शब्दरचना, ध्वनिसौन्दर्यं, सांस्कृतिकसंवेदनाः अपि समानतां वहन्ति। तावत् संस्कृतभारत्याः प्रणवाख्यभवनस्य उद्घाटनावसरे तमिलनाडुतः समायातः संस्कृतभारत्याः कश्चन विलक्षणः सदस्यः एतस्मिन् विषये विशदय्य निरूपितवान्। तमिळ्नाडुराज्ये वसुधया संस्कृतं पठितुं जनाः बहु उत्सुकाः। बहवः संस्कृतं पठितुम् इच्छन्ति। अस्माकं कार्यकर्तारः बहवः तत्र संस्कृतं पाठयन्ति। अस्माकमेव तत्र एकं प्रशिक्षणकेन्द्रमस्ति, भाष्यं संस्कृतशिक्षणकेन्द्रम् इति महादानपुरे करूर् जनपदे। तत्र जनाः आगत्य पठन्ति। बहुषु ग्रामेषु
जनाः संस्कृतं पठितुम् इच्छन्ति अस्माकं कार्यकर्तारः तत्र गन्तुं न शक्नुवन्ति इति कारणेन एव मन्दं मन्दम् अस्माकं संस्कृतकार्यं प्रचलति राजनैतिकदृष्ट्या सर्वकाराः सर्वे संस्कृतविरोधकार्यं वदन्ति तथापि ग्रामेषु जनेषु तस्य विरोधः नास्ति तेषां बहु स्नेहभावः प्रीतिभावः तमिळ् भाषायां 40% संस्कृतपदानि एव दैनन्दिनजीवने यदा वयम् उपयोगं कुर्मः तत्सर्वं संस्कृतपदमेव ते उपयोगं कुर्वन्ति सन्तोषः आनन्दः इत्यादि क्रियापदानां जलमेव तमिळ्नाडुराज्ये जलमेव उपयोगं कुर्वन्ति अनन्तरं तमिळ्नाडु जनाः इदानीमपि नामकरणमपि संस्कृतनाम एव उपयोगं कुर्वन्ति रामकृष्णन् रामचन्द्रन् सर्वमपि करुणानिधि तस्य पौत्रः उदयनिधि उदयसूर्यनिधि तेषां चिह्नमस्ति चिह्नम् इत्येव वदन्ति अनन्तरं जनप्रतिनिधिः इति एव वदन्ति एवं वदामः चेत् सर्वत्र संस्कृतस्य प्रयोगः एव अतः संस्कृतविरोधं वदन्ति इत्येव किन्तु जनानां जीवने संस्कृतं वर्तते एव नूनं संस्कृतिगताम् एकतामाश्रित्य संस्कृतस्य तुलनायां तमिळभाषायामपि समरूपाः शब्दाः दृश्यन्ते एव यैः उभयोः भाषयोः अन्तः सम्बन्धः सर्वथा प्रकाशते तावत् इत्यपि तेन अचिरात् स्पष्टीकृतम् वयं सर्वत्र जनान् बोधवल्करणं कुर्मः वस्तुतः तमिळ्भाषायां तत्र तिरुकुरळ् इति अस्ति अनन्तरं तत्र अरुणगिरिनाथ इत्यस्य तेषां गीतानि सन्ति अनन्तरं तिरुमूलवर् इत्यस्य ग्रन्थरचना अस्ति सर्वत्र तमिळ् संस्कृतं मिलित्वा तिरुप्पुगळ् इति अस्ति अनन्तरं शिवपुराणम् इति अस्ति सर्वत्रापि तमिळ् संस्कृतं मिलित्वा मिश्रणं कृत्वा ते रचितवन्तः इदानीमपि तानि पुस्तकानि ते सर्वे जीवन्ति एव किमर्थं चेत् संस्कृतं तमिळ् मिश्रणं कृत्वा कृतवन्तः इति कारणेन जीवन्ति एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते अभिनववार्ताभिः सह पुनः उपस्थास्यामः तावत् मङ्गलं भूयात्।